परमात्मने नमः। संस्कृतस्य महत्त्वं मञ्चासीनः अग्रगण्यः शिक्षाविज्ञो महोदयः ज्येष्ठश्रेष्ठसुधीजनाः प्रणमामि मुहुर्मुहुः। मम नाम सोनाली नागः अस्ति। अहं दशमी कक्षां पठामि। अद्य अहं संस्कृतस्य महत्त्वविषये वक्तुम् इच्छामि। संस्कृतं नाम देवी वागन अन्योखाता महर्षिभ्यः इति कवयः दण्डिनः बहुप्रसिद्ध उक्तिः। न केवलं देवीवाणी मानुष्यापि वाणी एषा इति प्रत्याभिज्ञानम् आवश्यकम् अस्माकम्। अतः एव अस्याः महत्त्वविषये विशेषचिन्तना कार्या जाता। सम् उपसर्गपूर्वक क्रुधातु तक् तप् प्रत्ययं विधाय संस्कृतम् इति निष्पादितम्। देवी वागन प्रकृति प्रत्यय विभाग आख्यसंस्काररूपेण संस्कृतम् इति उच्यते। इयमेव भाषा कोविदः वदन्ति धन्य अयं भारतदेशः यत्र समूल्य सति जनमानस पावनि भव्यभावुद भाविनि शब्दसन्ध्या प्रसविनि सुरभारती विद्यमानेषु निखिलेषु अपि भाग्यमयेषु अस्याः भाग्यमयं सर्वश्रेष्ठ सुसम्पत्र च वर्तते। इयमेव भाषा संस्कृतानां रापिलोके प्रथिता अस्ति। अस्माकं रामायण महाभारत ऐतिहासिकग्रन्थाः 4 वेदाः सर्वाः उपनिषदः 18 पुराणानि अन्यानि च महाकाव्यनाट्यादीनि अस्यामेव लिखितानि सन्ति। इयमेव भाषा सर्वसाम् आर्यभाषाणां जननी इति मन्यते। संस्कृतस्य गौरवं बहुविधज्ञानश्रोतं व्यापकत्वं च न कस्यापि भाषातत्त्वविद्भिः। संस्कृतं गौरवम् एव दृष्ट्या विषयः दृष्टिपथमानीयः सम्यक् उक्तम् आचार्यप्रवरेण दण्डिनः। संस्कृतं नाम देवीवागन व्याख्यात महर्षिभिः। व्यक्तित्वविकासाय संस्कृतं लण्डन् मध्ये सेण्ट् जेम्स् विद्यालये संस्कृतम् इति लण्डन् मध्ये सेण्ट् जेम्स् विद्यालये प्राथमिककक्षातः निर्बन्धविषयत्वेन संस्कृतम् इति पठनीयम् इति श्रुत्वा एकदा कश्चित् कार्यकर्ता विद्यालये अधिकारिणं पृष्टवान् किमर्थम् अत्र संस्कृतं पाठयति इति। तदा सः उक्तवान् मनुष्य मस्तिष्कस्य विकासाय संस्कृतभाषा बहुपयोगिनी शास्त्रज्ञानां निर्देशानुसारम् एषः प्रयोगः इति। तस्य परिणतफलं किम् इति जिज्ञासायां सत्यं सः पुनः उक्तवान् अति अद्भुतमयः अस्ति अस्य परिणामः। अधुना छात्राणां स्मरणशक्तिरपि बहु वर्धिता दृश्यते इत्यादि। संस्कृतं राष्ट्रस्य पुनरुद्धरणाय राष्ट्रस्य परमोन्नतस्थानस्य प्राप्त्यर्थम् उत्तमं साधनं भवति संस्कृतं। यदा यदा राष्ट्रस्य पुनरुद्धरणाय प्रक्रिया आसीत् तदा तदा यस्य कस्यापि संस्कृतज्ञस्य दायः तत्र लीनः स्यात् प्रयोगः असाधुः भवति। राष्ट्रं सहजम् इति कारणेन राष्ट्रनिर्माणम् इति प्रयोगः असाधुः भवति। राष्ट्रं स्वसंस्कृतिद्वारा संस्कृतिः स्वभाषाद्वारा एव जीवति इत्यतः संस्कृतज्ञस्य संस्कृतं जीवनं प्रथमं प्रधानं सोपानम्। पूर्वभारतं जगद्गुरुः आसीत् तथा समग्र पृथिवीतः अत्र आगत्य शिक्षणं प्राप्य स्वचरित्रं निर्मितवन्तः आसन्। तथा मनोः वचने एतद्देशप्रसूतस्य सकाशाम् अग्रजन्मनः स्वयं चरित्रं शिक्षेरेण पृथिव्यां सर्वमानवाः। महोदयाः संस्कृतम् ईश्वरस्य भाषा इति मन्यते। संस्कृतस्य न केवलं विकासः अभवत् अपितु संस्कृतिः अपि अभवत्। अतः तस्य नाम संस्कृतम् इति। धन्यशास्त्रम् आयुर्वेदः धनुर्वेदः राजनीतिः गन्धर्ववेदः इत्यादिषु विषयेषु संस्कृतः अतीव प्राचीनः। संस्कृतप्राचीनतमानि लिखितानि अभिलेखानि वेदेषु प्राप्यन्ते। संस्कृतस्य 2 रूपौ स्तः बौद्धिकं लौकिकं च। बौद्धिकसंस्कृतं प्राचीनसंस्कृतं बौद्धिकछन्दः इत्यपि कथ्यते। आधुनिकाः आर्यभाषाः संस्कृतेन सह निकटतया सम्बद्धाः सन्ति। पालिप्राकृत अपभ्रंश भाषा च संस्कृततः एव विकसिताः। संस्कृतशिक्षणेन भारतीय संस्कृतिः इतिहासः च गहनः बोधः भवति। अतः इदानीं संस्कृतस्य अतीव महत्त्वम्। धन्यवादः।